ओम श्री गणेशाय नमः। ओम भद्रम कर्णिभिः शृणुयाम देवः, भद्रम पश्ये माख्याभिर्यजत्राः, स्थिरे रंगे स्तुष्टुभां सहस्तनुभिः, व्यसेम देवहितं यदायुः। ओम स्वस्ति न इन्दो बुद्ध सवाः, स्वस्ति न पूषा विश्वभेदाः, स्वस्ति न स्तार्क्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पति ददातु। ओम शांतिः शांतिः शांतिः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं सख्या दत्मा असि नित्यं, ऋतं वाच्मि सत्यं वाच्मि अव त्वं माम् अवभक्तरम् अवश्रोतरम् अवधातरम् अवधातरम् अवानु चानम् अवशिष्यम् अवपश्चात् अवपुरस्तात् अवत्तरात् अवदक्षिणात् अवचर्द्वार्तात् अवधारात् सर्वतो मां पाहि पाहि समं तात्। त्वं वाङ्मय च त्वं चिन्मय, त्वं वाङ्मय च त्वं ब्रह्ममय, त्वं सच्चिदानन्दो द्वितीयो असि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयो असि। सर्वजगदिदं त्वत्तो जायते, सर्वजगद्यं त्वत्तस्तिष्ठति, सर्वजगद्यं त्वयि लयमेष्यति, सर्वजगद्यं त्वयि प्रत्येति। त्वं भूमिरापो अनलो अनलो नभः, त्वं चात्वरी वाक्पदनि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलधर स्थितो असि नित्यं। त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म पूर्वश्वरं गणादिं पूर्वमूर्चाय वर्णादिं तदनन्तरम् अनुस्वर परत्र अर्धुन्दुलसितं तारिणऋतम् एतत्तव मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यरूपम् अनुस्वरस्यान्त्यरूपं बिन्दुरुत्तररूपं नादसन्दनं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिञ्चित् गायत्री छन्दः गणपति देवता। ओं गंगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं परामं कुशधारिणं रथं च वरदं च हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धा अनुलिप्तंगं रक्तपुष्पे सुपूजितं भक्तानुकम्पिन देवं जगत्कारणम् अच्युतम् अभिभूतं च सृष्ट्यादे प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स्वयोगी योगिनां वरः। नमो भ्रातपतये नमः गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बधराय कदन्तराय विघ्नविनाशिने शिवश्रुताय से वरदमूर्तये नमो नमः। एतत् अथर्वशिष्य यो अदिते स ब्रह्म भूयाय कल्पते स सर्वनिर्विघ्नर्बाध्यते स सर्वतः सुखमेधते सायमध्यान दिवसकृतं पापं नाशयति प्रातराध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्राण्युञ्जानो पापद्भवति सर्वत्राध्यानो अपविघ्नो भवति धर्मार्थकाम मोक्षं च विन्दति। इदम् अथर्वशिष्यं शिष्यां देयं यो यदि मोहा दास्यति स पापियन् भवति सहस्रावर्तनात् यं यं कामम् अधीते तं तमनि न साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मीर्भवति चतुर्थ्यात्यं मनस्रणं जपति स विद्यावान् भवति तत्थर्वण वाक्यं ब्रह्माद्यवरणं विद्यत् न बिभेति कदाचनति यो दुर्वां कुरेर्यजति स वस्त्रवणपमो भवति यो लाजेर्यजति स यशुवान् भवति स मेधावान् भवति यो मोदकसहस्रण यजति स वाञ्छितफलम् अवाप्नोति यः साज्य समिद्भर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणानां सम्यग्ग्रहायित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यं प्रतिभा सान्निध्यो वा जप्त्या सिद्धमन्त्रोन् भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्य उपनिषत् अथर्ववेदीय गणपति उपनिषदं समाप्तः।